श्री गणेशाय नमः। विशिष्ट रोगौषध भावात् रोग प्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्माः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्य परियाप्य याप्यान् साध्यमयान् सिद्ध्य सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्ट रोगौषध भावात् रोग प्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्माः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुःपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्यपर्याप्ययाप्यान् साध्यमयान् सिद्ध्यसुयोगसङ्गाः निघ्नन्तं व्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन् गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुःपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्यपर्याप्ययाप्यान् साध्यमयान् सिद्ध्यसुयोगसङ्गाः निघ्नन्तं व्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं। दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज परियाप्य याप्यान् साध्यमयान् सिद्ध सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्ट रोगौषधबोधभावात् रोगभ्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज परियाप्य याप्यान् साध्यमयान् सिद्ध सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्ट रोगौषधबोधभावात्। रोगभ्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गद्वेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानां आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्यपर्याप्ययाप्यान् साध्यमयान् सिद्ध्य सुयोगसङ्गः निघ्नन्तं व्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीगणेशाय नमः। विशिष्टरोगौषधबोधभावात् रोगभ्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गद्वेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि। अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्यपर्याप्ययाप्यान् साध्यमयान् सिद्ध्यसुयोगसङ्गः निघ्नन्तं व्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन् गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्यपर्याप्ययाप्यान् साध्यमयान् सिद्ध्यसुयोगसङ्गः निघ्नन्तं व्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो। चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानां आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज परियाप्य याप्यान् साध्यमयान् सिद्ध सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्ट रोगौषधबोधभावात् रोगभ्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गाङ्गद्वेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्यन गदघनं स्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो। चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानां आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज परियाप्य याप्यान् साध्यमयान् सिद्ध सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्री गणेशाय नमः। विशिष्ट रोगौषधबोधभावात् रोगभ्रजाभाव विधान वीरं न तत्र यान्तश्च कदापि मोहं। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं परबुद्धसाङ्गाङ्गद्वेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्य विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्य धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सधातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्माः निश्चित्य पथ्यन गदघनं स्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निधाने लिङ्गेषु शान्तो च भवा प्रवृत्तो चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यर्बहुभिस्तु भावैः शरीरजातेर्गतपीडितानाम् आयुपरमाननयबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्ज्य परियाप्ययाप्यान् साध्यमयान् सिद्ध्य सुयोगसङ्गः निघ्नन्तं व्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि।